Hare Krishna. We are learning important verses from Srimad Bhagavatam. In the previous class, we learned 4.22.39 in the prose mode. Today we will learn the same shloka in the tune of Bhagavatam. So let us commence. Repeat after me. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Fourth canto, 22nd chapter. Prithu Maharaja's meeting with four Kumaras. 39th verse. In the tune, line by line, recite after me. Yat pada pankaja palasha vilasa bhaktya. Yat pada pankaja palasa vilasa bhaktya. Yat pada pankaja palasha vilasa bhaktya. Yat pada pankaja palasa vilasa bhaktya. Karmashayam gratitam udgratayanti santaha. Karmashayam gratitam Karmashayam gratitam udgratayanti santaha. Karmashayam gratitam udgratayanti santaha. Tadvannariktamatayo yatayo piruddha. Tadvannariktamatayo yatayo piruddha. Shroto ganastamaranam bhaj vasudevam. Shroto ganastamaranam bhaj vasudevam. Shroto ganastamaranam bhaj vasudevam. दो लाइन एक साथ. यत् पाद पंकज पलाश विलास भक्त्या कर्माशयं ग्रथितम् उद्ग्रथयन्ति सन्तः. यत्पाद पंकज पलाश विलास भक्त्या कर्माशयं ग्रथितम् उद्ग्रथयन्ति सन्तः. यत्पाद पंकज पलाश विलास भक्त्या. जिनको बोलना है मेरे साथ ही वो म्यूट करके बोलना, otherwise it becomes disturbance for everyone. When I am chanting, just listen, or if you want to chant simultaneously, you have to mute yourself. Yat pada pankaja palasha vilasa bhaktya karmashayam grathitam udgrantayanti santaha. यत्पाद पंकज विलास भक्त्या कर्माशयं ग्रथितम् उद्ग्रथयन्ति सन्तः. तद्वन्न रिक्तमतयो यतयोऽपिरुद्ध श्रोतो गणास्तमरणं भज वासुदेवम्. तद्वन्नरिक्तमतयो यतयोऽपिरुद्ध श्रोतो गणास्तमरणं भज वासुदेवम्. तद्वन्न
रिक्तमतयो यतयोऽपिरुद्ध श्रोतो गणास्तमरणं भज वासुदेवम् तद्वन्नो तद्वन्नोरिक्तमतयो रिक्तमतयो यतयोऽपि रुद्रा मयोऽपि सोतो श्रोतो गणास्तमरणं गणास्तमरणं भज वासुदेवम्। वासुदेवम्। पूरा श्लोक अच्छी तरह सुनकर अच्छी तरह से दोहराएं। यत्पादपङ्कजपलाशविलासभक्त्या कर्माशयं ग्रथितम् उद्ग्रथयन्ति सन्तः तद्वन्नरिक्तमतयो यतयोऽपिरुद्ध श्रोतो गणास्तमरणं भज वासुदेवम् पादपङ्कजपलाशविलासभक्त्या कर्माशयं ग्रथितमुद्ग्रथयन्ति तद्वन्नो रिक्तमतयो यतयो गणास्तमरणं भज वासुदेवं भज वासुदेवम्। One more time. यत्पादपङ्कजपलाशविलासभक्त्या कर्माशयं ग्रथितम् उद्ग्रथयन्ति सन्तः तद्वन्नरिक्तमतयो यतयोऽपिरुद्ध श्रोतो गणास्तमरणं भज वासुदेवम् Next verse 4.30.19. 30th chapter is the activities of the Chetas. Griheshu Avishatam cha api Pumsam Kushala Karmanam Matvarta Yata Yamanam Na Bandhaya Grihaha Mataha Griheshvavishatam chapi Pumsam Kushala Karmanam Madvarta Yata Yamanam Na Bandhaya Griha Mataha दो लाइन गृहेष्वाविशतां चापि पुंसां कुशल कर्मणाम् मद्वार्तायात यामानां न बन्धाय गृहा मताः
मद्वार्तायातयामानं न बन्धाय ग्रहामतः पूरा श्लोक। गृहेष्वाविशतां चापि पुंसां कुशलकर्मणां मद्वार्तायातयामानां न बन्धाय गृहामताः। विशतां चापि कुशलकर्मणं मद्वार्तायातयामानं न बन्धाय गृहमताः। Translation. Those who are engaged in auspicious activities in devotional service certainly understand that the ultimate enjoyer or beneficiary of all activities is the Supreme Personality of Godhead. Thus, when one acts, he offers the results to the Supreme Personality of Godhead and passes life always engaged in the topics of the Lord. Even though such a person may be participating in family life, he is not affected by the results of his action. भगवत गीता के नॉर्मल ट्यून में है ये श्लोक। गृहेष्वाविशतां चापि गृहेष्वाविशतां चापि गृहेष्वाविशतां चापि पुंसां कुशलकर्मणां पुंसां कुशलकर्मणां मद्वार्तायातयामानां न बन्धाय गृहामताः न बन्धाय गृहामताः दो लाइन। गृहेष्वाविशतां चापि पुंसां कुशलकर्मणां गृहेष्वाविशतां चापि पुंसां कुशलकर्मणां मद्वार्तायातयामानां न बन्धाय गृहामताः मद्वार्तायातयामानां न बन्धाय गृहामताः मतः नहीं है, मताः है, इलोंगेट करना। गृहे यस पूरा श्लोक। गृहेष्वाविशतां चापि पुंसां कुशलकर्मणां मद्वार्तायातयामानां न बन्धाय गृहामताः
गृहेष्वाविशतां पुंसां कुशलकर्मणां मद्वात्यायतयामानां बन्धाय गृहामतः One more time. गृहेष्वाविशतां चापि पुंसां कुशलकर्मणां मद्वार्तायतयामानां न बन्धाय गृहामताः गृहेष्वाविशतां चापि पुंसां कर्मणां Number 4.30.35. यत्र ईड्यन्ते तथाः मृष्टाः तृष्णायाः प्रशमः यतः निर्वैरं यत्र भूतेषु न उद्वेगः यत्र कश्चन यत्रेड्यन्ते कथा मृष्टाः तृष्णाया प्रशमो यतः निर्वैरं यत्र भूतेषु नोद्वेगो यत्र कश्चन दो लाइन यत्रेड्यन्ते कथा मृष्टाः तृष्णाया प्रशमो यतः निर्वैरं यत्र भूतेषु नोद्वेगो यत्र कश्चन पूरा श्लोक यत्रेड्यन्ते कथा मृष्टाः तृष्णाया प्रशमो यतः निर्वैरं यत्र भूतेषु नोद्वेगो यत्र कश्चन ट्रांसलेशन देखेंगे whenever pure topics of the transcendental world are discussed, the members of the audience forget all kinds of material hankerings, at least for the time being. Not only that, but they are no longer envious of one another, nor do they suffer from anxiety or fear. Let us learn in the tune, also in the normal Bhagavad Gita too.
यत्रेद्यन्ते कथामृष्टाः यत्रे यन्ते कदा मृष्टाः यत्रेद्यन्ते कथामृष्टाः यन्ते कदा मृष्टाः तृष्णाया प्रशमो यतः तृष्णाया यतः नहीं यतः यतः तृष्णाया प्रशमो यतः तृष्णाया निर्वैरं यत्र भूतेषु निर्वैरं यत्र भूतेषु निर्वैरं यत्र भूतेषु निर्वैरं यत्र भूतेषु नोद्वेगो यत्र कश्चन नोद्वेगो यत्र कश्चन नोद्वेगो यत्र कश्चन नोद्वेगो यत्र कश्चन दो लाइन यत्रेड्यन्ते कथामृष्टाः तृष्णाया प्रशमो यतः यन्ते कथामृष्टाः तृष्णाया प्रशमो यतः यत्रेड्यन्ते कथामृष्टाः तृष्णाया प्रशमो यतः निर्वैरं यत्र भूतेषु नोद्वेगो यत्र कश्चन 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 पूरा श्लोक यत्रेड्यन्ते कथामृष्टाः तृष्णाया प्रशमो यतः निर्वैरं यत्र भूतेषु नोद्वेगो यत्र कश्चन निर्वैरं यत्र भूतेषु नोद्वेगो यत्र कश्चन One more time. यत्रेड्यन्ते कथामृष्टाः तृष्णाया प्रशमो यतः निर्वैरं यत्र भूतेषु नोद्वेगो यत्र कश्चन आज सीखा हुआ श्लोक एक बार रिवीजन होगा 3 श्लोकास पहले वाला भी ले लीजिए यही ना पहला हाँ यस जी प्रभु जी 4.22.39 यत्पादपङ्कजपलाशविलासभक्त्या कर्माशयं ग्रथितम् उद्ग्रथयन्ति सन्तः तद्वन्नरिक्तमतयो यतयोऽपि रुद्ध श्रोतो गणास्तमरणं भज वासुदेवम् 4.30.19
गृहेष्वाविशतां चापि पुंसां कुशलकर्मणां मद्वार्ता यातयामानां न बन्धाय गृहामताः 4.30.35 यत्रेड्यन्ते कथामृष्टाः कृष्णाया प्रशमो यतः निर्वैरं यत्र भूतेषु नोद्वेगो यत्र कश्चन. Repeat after me. Hare Krishna, Hare Krishna, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Krishna Krishna, Hare हरे Hare Rama, Hare Rama, Hare राम Rama, Hare राम Rama Rama, Hare Hare, Rama राम Rama, राम Hare